हरि ओम्। इदानीम् आचार्य विल्वेश शर्मणाम् इदम् अन्तिमं सत्रमस्ति। पूर्वम् आचार्यैः स्वविषयः अध्याप्यते, अनन्तरं भवतां कृते तत्र जिज्ञासासमाधानं तत्र कर्तुम् अवसरः अस्ति। पूर्वम् आचार्यैः विषयः अध्याप्यते, अनन्तरम् अध्यापितात् विषयात् ये के अपि प्रश्नाः भवन्तः कर्तुम् इच्छन्ति तान् प्रश्नान् कर्तुं शक्नुवन्ति। सर्वेषां कृते अवसरः दीयते। इदानीम् आचार्यान् प्रार्थये यत् स्वकीयं सत्रं स्वीकुर्वन्तु। वृत्तधिरसमासाश्च इत्यस्मिन् सूत्रे शब्दरत्नम् उद्घाटयन्ति। प्रायः अस्माभिः यदा वृत्तधिरसमासाश्च इति सूत्रं पठितं, यद्यपि शब्दरत्नपङ्क्तीः न पठिताः, परन्तु सः अर्थः तमर्थं योजयित्वा एव मनोरमा योजिता इति कृत्वा ये मनोरमां पठितवन्तः इदानीम् अत्रत्य शब्दरत्नग्रन्थः भवतां क्लेशं न जनयति, परन्तु पङ्क्तिमात्रं पठनीयं। यत्र भवताम् अर्थः न स्फुरति तत्र मां वदन्तु, अहं मनोरमास्थं विषयं उक्त्वा योजयन् गच्छामि। वृत्तधिरसमासाश्च इति भवद्भिः सर्वैः योजितमेव गृहीतमिति मन्ये। तत्र मया तस्मिन् दिने उक्तम्, एकः स्त्रीप्रत्ययगानुपसर्जनेन इत्यस्मिन् विषये शङ्का प्रश्नः कृतः, समाधानं च अन्यया रीत्या उक्तं मूलकारेण। वस्तुतः यत् समाधानं वक्तव्यं तन्नोक्तम्। कुतः यथा प्रतिवादी यथा पृच्छति तदनुसारेणेव समाधानं वक्तव्यम् इति। तस्मिन् सन्दर्भे वस्तुतः किं समाधानं वक्तव्यम् इति। प्रतिबन्धी इत्युच्यते। प्रतिबन्धी नाम उभयोः पक्षयोः दोषः अस्ति। यत्र उभयोः पक्षः दोषः अस्ति अथवा उभयोः पक्षयोः समता वर्तते, तदा एकेन अपरः न पर्यनयोक्तव्यः। दोषः अवगतं वा? यत्र उभयोः समो दोषः तत्र अन्यतरः न पर्यनयोक्तव्यः। यः दोषः मम पक्षेपि अस्ति, यः प्रश्नं पृच्छति, प्रश्नकर्तुः सः अभिप्राय तादृश एव प्रश्नं पृच्छेत् यः तत्र उपायं च ब्रूयात्। स्वकीय अभिप्रायेण दोषो वार्येत। केवलं परकीयवादे दोषमात्रम् आरोप्य तत्र एतद्वादेन तत्र समाधानं न लभ्यते चेत् तादृश कथायां तादृशं न वक्तव्यं। वितण्डा इति भवति। वितण्डायां तु परदोष एव, तदर्थं सः वादकथा न भवति। वादे केवलं परदूषणं नाम वितण्डा इत्यस्य तत्त्वमुहुत्सा नास्ति। भवान् पृच्छति वा? भवानेव पृच्छति। तत्र तत्त्वबुभुत्सा नास्ति। तत्त्वबुभुत्सा नास्ति, परन्तु परमतं सम्यक् नास्ति इति प्रतिपादने एव तत्र तात्पर्यं। किं परमतं सम्यक् नास्ति इति तावन् प्रतिपादनेनपि स्वमतं सिद्ध्यति। कुतः कदाचित् परमतनिराकरणेन स्वमतं साधनीयम् इति एकं। वादे सः वादः इत्युच्यते। कदाचित् सर्वस्य एकविधा एव रुचिः किमर्थं भवति? परमतं दूषयामि, स्वमतं तु अनन्तरं साधयामि। अहं स्वमतं न साधयामि। त्वदीयः अभिप्रायः दुष्टः इति लोके भी तथैव व्यवहार। जो आप बोल रहे हो गलत है, मैं अच्छा है, मैं बाद में समझ लूंगा, है ना। वास्तविकं तद् अनन्तरं ज्ञास्यामः। वस्तुतः अग्रे तद् सार्थः। इदानीं तु चलति वादः नाम तत्त्वभूत्सव। एतद्विषये समाधानं च वक्तव्यं, वास्तविकमपि वक्तव्यम् इत्यभिप्रायेण मनोरमाकारेण तु स्त्रीप्रत्ययचानुपसर्जनेन इति शङ्का कृता। तस्य यया रीत्या सः प्रश्नपत्रो तयैव रीत्या समाधानम् अवोचति इत्युक्तं। तर्हि वास्तवं समाधानं तु वादे वक्तव्यं, तत्त्वकथायां तु वक्तव्यम् इत्यभिप्रायेण वस्तुतः अत्र कुत्र मूले कीदृशी शङ्का आसीत् तद्वदन्तु। अभिप्रायं वदतु। स्त्रीप्रत्यये अत्र राजकुमारी इति शब्दं स्वीकृत्य
तेन शङ्का कृता समासग्रहणं नियमार्थं नास्ति भवत्या गृहीतं वा यत् मनोरमायां यदस्ति तद् वदतु अत्र स्त्रीप्रत्ययचानुपसर्जनेन इति मैक् स्वीकरोतु मनोरमास्थं ग्रन्थं वदतु राजकुमारी इत्यत्र स्त्रीप्रत्ययचानुपसर्जनीय इत्यत्र केवलं तत्र स्त्रीप्रत्यये तदादिदेवः ततः पूर्वप्राक्तनग्रन्थः किं चिन्तयति समासग्रहणं नियमार्थमित्युक्तं नियमार्थं न विध्यर्थमेव किं राजकुमारी इत्यत्र सिद्ध्यर्थम् अपेक्षते विध्यर्थवादी शङ्कां करोति विध्यर्थवादी कथं शङ्कां करोति स्त्रीप्रत्ययचानुपसर्जनेन इति परिभाषा वर्तते तया परिभाषया किं स्त्रीप्रत्यये प्रत्ययग्रहणपरिभाषा न प्रवर्तते तावन्मात्रेण स्त्रीप्रत्यये तदादि तत्र किं जातं स्त्रीप्रत्यये तदा प्रत्ययग्रहणपरिभाषा न प्रवर्तते चेत् अयं किं जातं प्रत्ययान्तो जातः प्रत्ययान्तत्वात् पूर्वसूत्रेण न प्राप्तं पूर्वसूत्रेण अप्राप्ते तत्र राजकुमारी इत्यत्र विध्यर्थं समासग्रहणम् इति पूर्वपक्षिणा उक्ते तत्र समाधानं वस्तुतः किं समाधानं वक्तव्यम् अत्र स्त्रीप्रत्ययचानुपसर्जनेन इति न प्रवर्तते इति वक्तव्यं तथा अनुक्त्वा दीक्षितैः किं कृतम् अत्र अन्तरङ्गानकविधीन् बहिरङ्गो लुग् बाधते इति परिभाषा साहाय्यं स्वीकृत्य द्वितीयं समाधानम् उक्तम् वस्तुतः किं समाधानं वक्तव्यम् इति शब्दरत्नकारः वदन्ति अनुपसर्जन स्त्रीप्रत्ययविषये इत्यर्थः तस्य येन केनापि रूपेण ग्रहणे तन्निषेधः इत्यभिमानः शङ्कितुः अभिमानो नाम गर्वोऽभिमानोऽहङ्कारः अभिमानो नाम दुराग्रहः इत्यर्थः शास्त्रे लोके अभिमानो नाम भाषासु अभिमानो नाम स्वाभिमानं तत्र अभिमानं तु योग्यं शास्त्रे अभिमानस्तु दुराग्रहः इत्यर्थः नाम युक्त्यादिकं न स्वाभिमान इत्यत्र अभिमानशब्दस्य तु समीचीनः अर्थः अत्र तु अभिमानो नाम गर्वोऽभिमानोऽहङ्कारः इति दुराग्रहेण इव वदति तस्य येन केनापि रूपेण ग्रहणं नाम तत्र स्त्रीप्रत्ययचानुपसर्जनेन इति परिभाषा प्रत्याप्रत्ययग्रहणविषये न प्रवर्तते अनुपसर्जन स्त्रीप्रत्ययविषये एव प्रवर्तते उपसर्जन स्त्रीप्रत्ययविषये न प्रवर्तते इति अंशद्वयमस्ति तद् अंशद्वयं विस्मृत्य स्त्रीप्रत्ययमात्रे तदन्तविधिनिषेधः इति अभिप्रायवान् पूर्वपक्षी पृच्छति इत्यर्थः तस्य येन केनापि रूपेण ग्रहणे तन्निषेधः इत्यभिमानः शङ्कितुः राजकुमारी नन्वत्र प्रातिपदिकत्वस्य न फलं लिङ्गविशिष्टपरिभाषयैव तत्कार्यसिद्धेरिति चेन्न प्रातिपदिकत्व तद्व्याप्यधर्माणां लिङ्गप्रत्ययरहिते दृष्टानां तद्विशिष्टेनया अतिदेशेन तस्याः अत्र अप्रवृत्तेः इदमपि इदानीं सः पृच्छति राजकुमारी इत्यत्र किं विध्यर्थवादी किं पृष्टवान् राजकुमारी इत्यत्र समाससंज्ञासिद्ध्यर्थं प्रातिपदिकसंज्ञासिद्ध्यर्थं समासग्रहणम् इति खलु तत्र किमर्थं राजकुमारी इति लिङ्गबोधकप्रत्ययविशिष्टः खलु अतः प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषयैव तत्र किं जातं प्रातिपदिकसंज्ञायाः अभावेपि तत् प्रयुक्तं कार्यं भविष्यति इति कृत्वा राजकुमारी इत्यत्र प्रातिपदिकसंज्ञाद्वारा यत् सुबादिनिष्पत्तिरपेक्षते तदर्थं नापेक्षते खलु इति पृष्टे कदा लिङ्गविशिष्टपरिभाषा अयमपि अंशः मुख्यः सः कीदृशः प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणमिति कदा प्रवर्तते प्रातिपदिकत्व तद्व्याप्यधर्माणां लिङ्गप्रत्ययरहिते दृष्टानां तद्विशिष्टे अनयादिदेशः पश्यन्तु लिङ्गबोधकप्रत्ययरहिते दृष्टः तरुणशब्दः तरुणी इति शब्दः पूर्वं तु तरुणशब्दः कुम्भशब्दः खलु अयस्कुम्भी इत्युदाहरणम् उक्तं कुम्भशब्दग्रहणे कुम्भीशब्दस्यापि ग्रहणम् अनया परिभाषया भवति तदा अयस्कुम्भी इति प्रयोगः सिद्ध्यति इति मूलकारेण उक्तम् इदानीं प्रातिपदिकत्व अयं यः धर्मः लिङ्गबोधकप्रत्ययविशिष्टः कुम्भी इत्यत्र ञी प्रत्ययः कुम्भः इत्यस्मिन् प्रातिपदिकत्वमस्ति वा न वा ञी प्रत्ययरहिते कुम्भः इत्यस्मिन् शब्दे प्रातिपदिकत्वमस्ति वा न वा अतः प्रातिपदिकत्वा तद्व्याप्य धर्माणां
लिंगबोधक प्रातिपदिकत्व तद्व्याप्य धर्माणां लिंग प्रत्ययरहिते दृष्टानां यदा कुंभ इत्यस्मात् शब्दात् ङी प्रत्ययः न कृतः ततः प्राक् यः कुंभ शब्दः तस्मिन् यो धर्मो दृष्टः प्रातिपदिकत्वरूप धर्मो वा कुंभत्वरूप धर्मो वा यः धर्मः दृष्टः सः धर्मः लिंगबोधक प्रत्यय विशिष्टेपि अतिदेष्टुं शक्यते इति परिभाषया उच्यते। राजकुमारी इत्यत्र तथा स्थितिर्नास्ति। कुतः कुमारशब्दात् वयसि प्रथमे इति सूत्रेण ङी प्रत्यये कुमारी इति जाते तादृशकुमारी शब्दस्य राजन् शब्देन षष्ठी तत्पुरुषे राज्ञः कुमारी इति जाते इदानीं भवता राजकुमारी इत्यत्र यः राजकुमारशब्दः तस्मिन् प्रातिपदिकत्वमस्ति वा? कुतः कुमारी शब्द प्रथममेव मया कुमारी शब्दः निष्पादितः अनन्तरं राजन् शब्देन समासः कृतः स खलु राजकुमारी इत्यस्य अर्थः। अत्र तु सा कर्मधारयसमासस्तु न सम्भवति। राज्ञः राजकुमारी इत्यत्र तु अवश्यं षष्ठी तत्पुरुष एव इति कृत्वा तत्र कुमारी शब्दे कुमारशब्द राजकुमारी इति समुदाये तत्र यः स्त्रीप्रत्ययः श्रूयते स्त्रीप्रत्यय लिंगबोधक प्रत्यय विशिष्टः ङी प्रत्ययः तद्गृहीते राजकुमार इत्यस्मिन् प्रातिपदिकत्वं नास्ति। अतः तत्र प्रातिपदिकत्वं नास्ति इति कृत्वा तत्र लिंगविशिष्टपरिभाषा न प्रवर्तते। तदेव उक्तं प्रातिपदिकत्व तद्व्याप्य धर्माणां लिंगप्रत्ययरहिते दृष्टानां तद्विशिष्टे अनयाधिदेशः। ततः कुंभ इत्यस्मिन् प्रातिपदिकत्वम् अनुभूतम् इति कृत्वा कुंभी इत्यत्र अतिदिश्यते इति कृत्वा अयस्कुंभी इत्यत्र कार्यं भवति। राजकुमारी इत्यत्र कुमारी शब्देन समासः इति कृत्वा राजकुमारशब्दे प्रातिपदिकत्वमस्ति अतः कुमारी शब्दोऽपि गृह्यते। परन्तु राजकुमारशब्दे तु तत्र प्रातिपदिकत्वं नानुभूतम् इति कृत्वा लिंगबोधकप्रत्ययरहिते राजकुमार इत्यत्र राजकुमारे प्रातिपदिकत्वं नानुभूतम्। अतः ङी प्रत्ययोऽपि प्रातिपदिकात् भवति कुमाररूपप्रातिपदिकात् च इदमस्ति। गौरी इत्यादि स्थलेष्वपि लिंगबोधकप्रत्ययरहिते गौरादिशब्दाः सन्ति। देव गणेपि गौरी शब्दास्तु गौरादिशब्दैव पठितः। रमाशब्दः एते शब्दाः सन्ति खलु। यद्यपि लोके गौरशब्दस्य प्रयोगः पुंलिङ्गे अस्ति गौरः इत्यस्ति तस्यैव गौरी इति प्रयोगः। गणे पाठात् ङीष् प्रत्ययो जातः स्वरार्थः परन्तु सः प्रसिद्धः। परन्तु राजकुमार इत्यत्र तु कुमारी राजकुमार इत्यत्र तु एवं न प्रष्टव्यं। राजकुमारः इति पुंलिङ्गेन भवति सः अन्यः शब्दः कुमारशब्दः तेन समासः। इदानीं पूर्वमेव कुमारी शब्दः निष्पन्नः इति कृत्वा अत्र लिंगबोधकप्रत्यय प्रातिपदिकग्रहणे लिंगविशिष्टस्यापि ग्रहणमिति परिभाषया अत्र प्रातिपदिकत्वकार्याणि प्रातिपदिकत्वप्रयुक्तकार्याणि द्रष्टुं न शक्यन्ते इति कृत्वा अवश्यं किं कर्तव्यं नियम एव स्वीकर्तव्यः इति एकः विशेषः उक्तः। न च तद्विशिष्टे अनया अतिदेशेन तस्याः अत्र अप्रवृत्तेः न च ङी ब्रहीते राजकुमार इत्यादौ तदस्ति नाम प्रातिपदिकत्वम् अस्ति। ज्ञापग्रहणं तु अन्यार्थम् इति वक्ष्यते। ज्ञापग्रहणं तु अन्यार्थं वक्ष्यते नाम अग्रे ज्ञापकं मूले ज्ञापकत्वं खलु उच्यते। इदानीं शङ्कितुः कः आशयः? सूत्रे ज्ञापग्रहण प्रातिपदिकादित्यस्य ज्ञाप प्रातिपदिकादिति ज्ञापग्रहणमस्ति। प्रातिपदिकापेक्षया ज्ञन्ताद् आवन्तात् सुवुत्पत्तिः। यतः सूत्रकारः ज्ञन्ताद् आवन्तात् प्रातिपदिकादिति अधिकारसूत्रे पृथक् पृथक् ग्रहणं करोति ज्ञन्तस्य प्रातिपदिकत्वं नापेक्षिते इत्येव खलु अभिप्रायेण ज्ञन्ताद् आवन्तादिति पृथक् न्यस्तं करोति। यदि ज्ञन्तस्यापि प्रातिपदिकत्वं स्यात् तर्हि ज्ञाप प्रातिपदिकादिति किमर्थं ब्रूयात्? इदं सूत्रमेव अनेन सूत्रेणैव सूत्रकारः ज्ञन्तस्य आवन्तस्य च प्रातिपदिकत्वं नापेक्षते इति स्वयं सूचयति। तथापि सत्यं समीचीनमेव परन्तु तदर्थं कौमुदीकारेण मूलकारेण तथा न स्वीकृतं खलु। ज्ञन्तं ज्ञापग्रहणम् अन्यार्थम् इत्युक्तम् इति कृत्वा तदर्थमिति इदानीं वक्तुं न शक्यते। अभिमानानुसारेणैव उत्तरयति। इदं दृष्ट्वा मया उक्तं सुलभत्वादिति यथोद्देशे इदं यदि तु अस्य निषेधस्य प्रत्ययग्रहणपरिभाषा शेषत्वम् एवञ्च यथा सा प्रत्ययग्रहणे एव न तु प्रत्ययाप्रत्ययग्रहणे इति उगितश्च इति सूत्रे भाष्ये स्पष्टं तथा अयं निषेधोऽपि
स्त्री प्रत्यय मात्र ग्रहणे यत् स्त्री प्रत्यय ग्रहणे इत्युच्यते तदा न दोषः समुदायस्य प्रत्ययान्तत्वाभावात् इति दिक्। किं वदति इदानीं स्त्री प्रत्ययचानुपसर्जनेन इति सूत्रम् इति परिभाषावाक्यं यद्वर्तते तद् प्रत्ययग्रहणे च पञ्चम्याः इति परिभाषायाः निषेधात्मिकम्। प्रत्ययग्रहण पंचकम् इति प्रत्ययग्रहणे यस्मात् स विहितस्तदादेः स्वतन्त्रस्य ग्रहणम् इत्यत्र निषेधद्वयम्। किं तद् द्वितीयम् एकः संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति स्त्री प्रत्यये चानुपसर्जनेन अनुपसर्जन स्त्री प्रत्यय विषये तदादिनियमो नास्ति इति प्रत्ययग्रहण परिभाषया यः तदन्तविधिः लब्धः तन्निषिध्यते इति। तत्र उत्सर्गसमानदेशाः अपवादाः इति एकः सामान्यतः नियमः। अस्य व्यभिचारो भवति परन्तु अवगमार्थम् उच्यते। यदा एकस्य अपवादता उच्यते तद् असति बाधके उत्सर्गे ये धर्माः सन्ति ये यानि निमित्तानि सन्ति ये नियमाः सन्ति ते नियमाः अपवादेपि ते अनुवर्तनीयाः एव। सति बाधके तु त्यज्यते। उत्सर्गे अयं नियमः उत्सर्गः नाम प्रत्ययग्रहणे यस्मात् स विहितस्तदादेः तदन्तस्य ग्रहणमिति परिभाषायां कंडीशन् किं कृतम् इत्युक्तौ उगितश्च इति सूत्रभाष्यप्रामाण्येन प्रत्ययग्रहणे यस्मात् स विहितः प्रत्ययग्रहणं नाम प्रत्ययग्रहणे तदन्तविधिः न प्रवर्तते इति उगितश्च इत्यस्ति खलु। उगितश्च इति यद् उगित्वप्रयुक्तं कार्यं तद् उगित्वं प्रत्ययेपि भवति प्रत्ययभिन्नेपि भवति इति कृत्वा उगितश्च इत्यादि स्थलेषु प्रत्ययग्रहणपरिभाषा कार्यं न करोति। अतः यः धर्मः प्रत्ययसाधारणः तत्र प्रत्ययग्रहणे यस्मात् स विहितस्तदादेः तदन्तस्य ग्रहणमिति न कर्तव्यम्। अतएव कुरुचरी बहुकुरुचरी इत्यादि शब्दानां प्रयोगं वक्ष्यन्ते। अतः उगित यत्र प्रत्ययमात्रवृत्तिधर्मः तत्रैव प्रत्ययग्रहणे यस्मात् स विहितस्तदादेः तदन्तस्य ग्रहणमिति परिभाषया तदादि तदन्तशब्दस्वरूपस्य ग्रहणम् इति नियमः। यत्र उगित्वस्थले उगितश्च इत्यादि स्थलेषु तदन्तं ग्राह्यं तदादि तदन्तशब्दस्वरूपं ग्राह्यम् इति कोऽपि नाम यस्मात् प्रत्ययः विहितः तदादि तदन्तशब्दस्वरूपमेव ग्राह्यमिति प्रत्ययसाधारणविषये अयं नियमो नास्ति इति परिभाषेन्द्रशेखरेपि व्यवस्थापितं। तस्य अपवादश्चेत् असति बाधके ते सः नियमः अत्रापि अनुवर्तते इति कृत्वा अयं न्यायः अवश्यं प्रवर्तनीयः। सः अस्य खलु अपवादः सः यत्र प्रवर्तते तत्र खलु बाधनीयं। तद् प्रत्ययसाधारणे तन्न प्रवर्तते चेत् इदमपि तत् प्रत्ययसाधारणे प्राप्ति निषेधो हि सर्वत्र प्राप्तिपूर्वकः। इदानीं खलु निषेधो हि प्राप्तिपूर्वकः। प्राप्तिं विना यः पाठार्थं नैव आगच्छति तं प्रति मा आगच्छ तावदेव न हन्तव्यः इत्युच्यते खलु। न हिंस्यात् सर्वभूतानि ब्राह्मणो न हन्तव्यः इत्यादि उच्यन्ते खलु। तद् यद्यपि तत् सर्वं प्रत्येव तद्वाक्यं विहितमस्ति परन्तु इदानीम् अहम् अत्र उपविष्टः सर्वं प्रति उक्तमिति कृत्वा मां प्रति ब्राह्मणो न हन्तव्यः इति वक्तव्यं वा? किमर्थं वक्तव्यं? यदि अहं हनने प्रयुक्तः यदि हनने प्रवृत्तः तदा हिंसा न कर्तव्या इति माम् उपदेष्टव्यम्। अहं हिंसायामेव न प्रवृत्तः यद्यपि तद्वाक्यं साधारणेन प्रवृत्तं सर्वान् प्रत्येव प्रवृत्तं सर्वान् प्रति प्रवृत्तमपि वाक्यं सर्वदा सर्वं प्रति अप्रवृत्तं प्रति न बोधयति। तथा सः तथैव अस्ति खलु। अप्रवृत्य निषेधेन यत् फलं हननाभावः तत् सिद्धमेव अस्ति इति कृत्वा तं प्रति तद्वाक्यं न प्रवर्तते। इदानीम् आगत्य ब्राह्मणं न हन्यादिति सर्वस्मिन् न वक्तव्यं प्रवृत्तं प्रत्येव वक्तव्यं। सर्वं तर्हि सर्वसाधारणं किं जातं सर्वं प्रति यः सर्वेषु यः कोऽपि प्रवर्तेत तं प्रति इदं वाक्यमुच्यते हिंसा मा कुर्यात् हिंसनं न कर्तव्यं मा हिंस्यात् सर्वभूतानि इति सर्वं प्रति उच्यते इति कृत्वा तत् सर्वसाधारणं जातं। परन्तु यदा प्रवृत्तिरस्ति तदा एव वाक्यं प्रवर्तते। प्रवृत्तिर्नास्ति चेत् तदा किमपि तस्य बलमेव नास्ति। तद्वत् अत्र प्राप्तिर्वक्तव्या। कीदृश प्रत्ययग्रहणपरिभाषा प्रवर्तते चेत् प्रत्ययग्रहणे स्त्री प्रत्ययचारुपसर्जनेन इति निषेधः कर्तव्यः। प्रत्ययग्रहणपरिभाषा प्रत्ययसाधारणे न प्रवर्तते चेत्
तद्विषये स्त्रीप्रत्ययेन अनुपसर्जन स्त्रीप्रत्ययनिषेधः अपि किमर्थं निषेधः कर्तव्यः तर्हि न प्रवर्तते इति जातम् उत्सर्गः प्रवर्तते चेत् अपवादः तत्र प्रवर्तते उत्सर्गस्यैव स्थलं नास्ति चेत् मम अपवादस्य सुतरां स्थलं नास्ति इति जातम् इति कृत्वा उत्सर्गस्यैव स्थानं न तदेव उक्तं पश्यन्तु यथो यदि तु निषेधस्य प्रत्ययग्रहणपरिभाषा शेषत्वम् उच्यते नाम अपवादत्वम् उच्यते तत् शेषत्वम् उच्यते यदि निषेधस्य प्रत्ययग्रहणपरिभाषा शेषत्वम् एवञ्च यथा सा नाम प्रत्ययग्रहणपरिभाषा प्रत्ययग्रहणे एव न तु प्रत्ययग्रहणे इति उगितश्च इति सूत्रभाष्यप्रामाण्यात् स्वीक्रियते तथा अयं निषेधोऽपि स्त्री प्रत्यय मात्र ग्रहणे न तो स्त्री प्रत्यय ग्रहणे इत्युच्येत अत्रापि इदमेव अत्र प्रकृते किं जातम् अत्र कः किं विधीयते प्रातिपदिकत्वं किं प्रातिपदिकत्वं स्त्री प्रत्यय प्रकृतेरेव अस्ति वा अन्यस्य नास्ति वा अतः स्त्री प्रत्यये स्त्री प्रत्ययेपि प्रातिपदिकत्वम् अस्ति तद्रहितं भिन्नेपि अस्ति इति कृत्वा स्त्री प्रत्यय साधारणे अनुपसर्जन किं स्त्री प्रत्यये च अनुपसर्जनेन इति निषेध एव नास्ति इति चेत् अयं पूर्वपक्षोऽपि व्यर्थः अत्र यत्र समाधानम् उक्तं तदपि व्यर्थम् इदं वास्तवं समाधानम् इदं तु अवश्यं वक्तव्यं ते किं नावगतं मैक् स्वीकरोतु मम कथने मम कापि जामिता नास्ति भवता यन्न गृहीतं तत् पृच्छ्यते चेत् तदेव वदामि अन्यथा अहं पुनः रामः रामः रामो रामः इत्यारभ्य एव वदामि अहं यत् ज्ञातं यत्र उत्सर्गः न प्रवर्तते तत्र तस्य बाधकोऽपि न प्रवर्तते तर्हि इदानीं प्रत्ययग्रहणपरिभाषा प्रत्ययग्रहणपरिभाषा प्रत्ययसाधारणे न प्रवर्तते अस्य कः अभिप्रायः किं न ज्ञातम् प्रत्ययग्रहण परिभाषा प्रत्यय अप्रत्यय सामान्य ग्रहणे न प्रवर्तते उगितश्च इत्यस्ति खलु उगित्वं कुत्र कुत्र वर्तते केवलं प्रत्ययमात्रे भवति वा सर्वत्र भवति इत्युक्तौ कुत्र कुत्र भवति आदेशेपि भवितुमर्हति आगमेपि भवितुमर्हति प्रत्ययेपि भवितुमर्हति कुत्रापि भवितुमर्हति विशेषतः आदेशे एवं प्रत्यये अप्रत्यये च अयं धर्मः भवितुमर्हति अतः अयं धर्मः कीदृशः जातः प्रत्ययसाधारणो जातः साधारणमिति वा प्रत्ययसाधारणो जातः एतादृश प्रत्ययसाधारणस्थले प्रत्ययग्रहण तदादितदन्तशब्दस्वरूपमेव ग्राह्यम् इति निर्बन्धो नास्ति अतः उदाहरणार्थम् उगितश्च इत्यस्य किम् उदाहरणम् उच्यते वनचरी वा खलु तत्र तदादितदन्तशब्दस्वरूपमेव ग्राह्यम् इति नास्ति तदतिरिक्तमपि इतोपि बहु पचति इति तद् विशिष्टमपि तदादितदन्तशब्दस्वरूपं नास्ति इति कृत्वा उभयं प्रवर्तते कुतः प्रवर्तते इत्युक्तौ तदेव तेन उक्तम् उगितश्च इति सूत्रभाष्ये भाष्यकारैः एतादृश प्रत्ययसाधारणे अस्याः परिभाषायाः सञ्चारो न कर्तव्यः इति व्यवस्थापितं तद्व्यवस्थानुसारेण प्रत्ययग्रहणे प्रत्ययग्रहणपरिभाषा न प्रवर्तते चेत् तदपवादभूतापि परिभाषा प्रत्ययसाधारणे अंशे न प्रवर्तते इदानीं प्रत्ययसाधारणः धर्मः कः प्रकृते प्रातिपदिकत्वं तस्मिन् अंशे प्रत्ययग्रहणपरिभाषा न प्रवर्तते तदपवादभूता स्त्रीप्रत्ययेचानुपसर्जनेन इति परिभाषा अपि न प्रवर्तते यदा स्त्रीप्रत्ययेचानुपसर्जनेन इति परिभाषा न प्रवर्तते तर्हि मूलकारेण राजकुमारी इत्यत्र तर्हि राजकुमारी इत्यत्र किं जातं स्त्रीप्रत्ययः इति तत्र तदादिनियमो जातः इत्यर्थः राजकुमारी इत्यत्र पूर्वसूत्रेणैव सिद्धः इत्यर्थः पूर्वसूत्रेण सिद्धे नियमार्थं तदवस्थमेव अतः शङ्कैव नास्ति इति समाधानम् इदं भवतां निकटे इदमस्ति वा परिभाषेन्द्रशेखरपुस्तकमस्ति वा कस्यचित् निकटे एकं उगितश्च इत्यस्य एकं समीचीनम् उदाहरणं
पश्यतु प्रत्ययग्रहणे यस्मात् सविहितस्तदादे स्फुटं तस्य ग्रहणम् परिभाषायाः अन्तरे प्रत्ययमात्रग्रहणे एषा न तु प्रत्ययग्रहणे इति उगितश्चायसूत्रे भाष्ये स्पष्टम् इति कृत्वा तत्र निर्गोमति इत्यादौ प्रकृतपरिभाषया नीपो अप्रवृत्तिमाशङ्क्य प्रत्ययग्रहणे उच्यते न चेदं प्रत्ययग्रहणं वर्णोऽप्युगितो प्रत्ययोऽप्युगितो प्रादिपदिकमपि उगिदित्युक्तं तेन निरुक्तार्थः स्फुटति इति भाष्यकारैः किमुक्तम् उगितश्च सूत्रे निर्गोमती शब्दः स्वीकृतः निर्गोमती इति गोमती शब्दस्य इदानीं गोमती शब्दे एव उगितन्तः निर्गोमती शब्दः उगितन्तो नास्ति यदि प्रत्ययग्रहणे परिभाषा उगितश्च इति सूत्रे प्रवर्तेत उगित् प्रत्ययः यस्मात् विहितस्तदादि तदन्तशब्दस्वरूपं नाम मधु प्रत्ययः उगित् प्रत्ययः सः यस्मात् विहितस्तदादि तदन्तशब्दस्वरूपं नाम किं गोमत् शब्द एव स्यात् निर्गोमती शब्दात् उगितश्च इति न कर्तव्यं भाष्यकारः निर्गोमती शब्दे उगितश्च इति सूत्रेण गीपं कुर्वन्ति तत्र हि निर्गोमती इत्यादौ प्रकृतपरिभाषया नीपः अप्रवृत्तिमाशङ्क्य प्रत्ययग्रहणे यस्मात् वेदस्तदादेस्तदन्तस्य ग्रहणमिति परिभाषया निर्गोमती शब्दात् नीप् प्रत्ययः न स्यात् उगितश्च इति नीप् प्रत्ययो न इत्याशङ्क्य तथा अवश्यं भवति प्रत्ययग्रहणे इत्युच्यते न चेदं प्रत्ययग्रहणम् कुतः अयं प्रकृते गोमति इति मधुप्रत्ययः प्रत्ययग्रहणमेव खलु इत्युक्तौ वर्णोऽपि उगितु प्रत्ययोऽपि उगितु प्रातिपदिकमपि उगिदित्युक्तं तेन प्रत्ययग्रहणपरिभाषाय प्रत्ययविषये प्रत्ययग्रहणपरिभाषा न प्रवर्तते तदेव वदति तत्र अपवादभूता इयमपि तत्र न प्रवर्तते सोऽपि अंशः परिभाषेन्दुशेखरे उक्तः प्रत्ययग्रहणे च पञ्चम्याः इति अनन्तरं परिभाषा अनन्तरं संज्ञाविधौ प्रत्ययग्रहणे तदन्त उत्तरपदाधिकारे प्रत्ययग्रहणेन तदन्तग्रहणं स्त्री प्रत्यये चानुपसर्जनेन अस्याः प्रत्ययग्रहणपरिभाषायाः अपवादत्वात् तदेकवाक्यतापन्नत्वाच्च अत्रापि ग्रहणपदसम्बन्धेन स्त्रीप्रत्ययसामान्यग्रहणे तद्विशेषग्रहणे एव इयं परिभाषा प्रवर्तते न तु स्त्रीप्रत्ययग्रहणे इति परिभाषेन्दुशेखरे उक्तम् अनेनैव नागेशकृतत्वम् अवगम्यते पङ्क्तीनां सारूप्यं भवति अत्रयाः पङ्क्तयः भवन्ति शब्दरत्ने ताः एव पङ्क्तयः परिभाषेन्दुशेखरे उपलभ्यन्ते शेखरेपि उपलभ्यन्ते इति कृत्वा किञ्चित् द्वित्रिपदा व्यत्यासेन ताः एव पङ्क्तयः उपलभ्यन्ते इति कृत्वा शब्दरत्नग्रन्थोऽपि नागेशेनैव स्वगुरुनाम्ना लिखितः इति वस्तुतः तत्र का कथा अस्ति इत्युक्तौ हरिदीक्षितः इति एते सर्वे विरोधिनः न सन्ति प्रातः अपि मया वक्तुं चिन्तितं मनोरमाकारेण यदा मनोरमा रचिता तस्मिन् काले सर्वदा विरोधः कदा भवति इत्युक्तौ अनन्तरकालिकैः विरोधो न भवति स्वसमकक्षीरेव विरोधः भवति अत एव द्वौ समानव्युत्पन्नौ मिलित्वा समकालीनौ खलु स्टेटस् यदस्ति तौ धनिकौ वा तौ व्युत्पन्नौ वा सम्यक् न भाषेते अनन्तरं सम्यक् भाषेते किमर्थम् इत्युक्तौ परस्परं स्पर्धादिः अनेकं कारणं भवति तत्र यदा वयः वर्धते तदैव तस्मिन् काले नाम
भट्टोजीदीक्षितानां जीवनकाले ये स्वसमकक्ष्याः अत्यन्तं निपुणाः विद्वांसः आसन् तेषु बहवः एनम् अङ्गीकृतवन्तः, बहवः विरोधं च कृतवन्तः। विरुद्धेषु कश्चन एक महान् अस्ति जगन्नाथपण्डितः। जगन्नाथपण्डितस्य प्रभावः सामान्यो नास्ति। जगन्नाथः तस्य जीवनकाले एव अत्यन्तं प्रसिद्धः आसीत्। जगन्नाथश्च अस्य सहपाठी इति अन्यथा न किं बहु अस्ति, सहपाठी इत्येव प्रसिद्धिरस्ति। केचन सहपाठी नास्ति इति वदन्ति, परन्तु समानकालिकौ समानवयस्कौ च। जगन्नाथेन तु अनेन अस्य उपरि बहु प्रताडनमेव यदुच्यते तत् खण्ड्यते। जगन्नाथस्य तु बुद्धिः तादृशी अस्ति, पूर्वोक्तं महाराजस्य तथा उक्ता खलु, तादृशी बुद्धिः अपि समर्थनीयं चेत् समर्थयितुं प्रभवति, खण्डनीयं चेत् खण्डयितुं प्रभवति। तादृशमतिरस्ति। तेन मनोरमा कुचमर्दिनी खलु, मनोरमा कुचमर्दिनी नाम्ना इति ग्रन्थः रचितः। काव्यमयं तद्, विषयः न भवति, खण्डने एव तत् कोऽपि पङ्क्तेः समन्वयः एव न क्रियते, केवलं खण्डनं। मया सः ग्रन्थः पठितः। तत्रत्य किं तद् निखिलविद्वन्मुकुटमयूखमाला लालितचरणकमलानां गीर्वाणगणगौरवम् एवं साहित्यरीत्या भवति। गीर्वाणगणगौरवग्राममांसलमहिमण्डिताखण्डमहीमण्डलानां श्रीगुरुचरणानां एतादृश व्याकरणम् अल्पं साहित्यमधिकं, ग्रन्थस्तु व्याकरणग्रन्थः। तैः सर्वत्र प्रताडनमेव कृत्वा तादृशैः द्वित्रिभिः, केवलं जगन्नाथेन न, तादृशाः महान्तः विद्वांसः कौमुद्याः उपरि ये प्रहारं कृतवन्तः तेभ्यः रक्षणार्थमेव एते शब्दरत्नादयः ग्रन्थाः आगताः। अस्माभिः किं चिन्त्यते, मनोरमां शब्दरत्नकारः खण्डयति इति। मनोरमाकारम् अन्ये खण्डितवन्तः। मनोरमां रक्षयितुमेव एते प्रयासं कृत्वा शब्दरत्नरूपं व्याख्यानम् अकरोत्। कुतः? इदं मनोरमाकारस्य अयमभिप्रायः। अत एव पङ्क्ति इदानीं प्रातः मूलमनोरमाकारस्य अयमभिप्रायः इति स्वकीयम् अभिप्रायं किमर्थं वदति इत्युक्तौ अत्र जगन्नाथादिभिः बहुपराक्रान्तं वर्तते। भो तथा नास्ति, दीक्षितस्यापि अयमेव अभिप्रायः, मनोरमाकारस्यापि अयमेव अभिप्रायः इति जगन्नाथादिभिः रक्षयितुम् एवं व्याख्यानम् अकरोत्। तत्र केचन अंशाश्च स्वीकृताः, जगन्नाथादिभिः उक्ताः इदानीं समाधातुं न शक्यन्ते, तादृशाश्च युक्तयश्च स्वीकृताः तत् स्वमते अस्ति। तत्र तु स्वयमेव उक्तं, परन्तु एतादृश पङ्क्तिसमन्वयः कर्तव्यः, तदा बहु रक्षणार्थमेव। अतः शब्दरत्नग्रन्थस्तु मनोरमा रक्षणार्थमेव आगतम् इति। इतरेभ्यः यद् दुष्टं व्याख्यानं कृतं तेभ्यः रक्षणार्थमेव शब्दरत्नग्रन्थः। एवञ्च यथा स्त्रीप्रत्ययमात्रग्रहणेन तु स्त्रीप्रत्ययग्रहणे इत्युच्यते तदा न दोषः। समुदायस्य प्रत्ययान्तत्वाभावादिति यत्र यत्र दिग् इत्युच्यते इदमपि ज्ञायते खलु। यत्र दिग् इत्यस्ति विचारः न समाप्तः इत्यर्थः। इतोपि विचारणीयः अस्ति। मूलोक्तोऽपि अंशः आलोचयितुं शक्यते इति दिगर्थस्तु इत्यनेन स्वयं व्याख्याता ये पठन्ति तेषामपि किञ्चित् होम्वर्क् दातव्यं खलु। दिग् इत्यनेन व्याख्यातॄणां कार्यं दीयते, अत्र अन्यथापि योजयितुं शक्यते इति। अतः भैरव्यादिषु चित्रप्रभादिषु दिगर्थस्तु इत्यारभ्य स्वकीयप्रतापं तत्र प्रदर्शयन्ति। असूर्यं पश्याः इति इदम् अस्माभिः प्रायः अत्रत्यः सम्पूर्णः ग्रन्थः पठितः। इदमेकं मुख्यं। शशशृङ्गादिपदानां च बौद्धे तस्मिन् शक्तिरिति न तदर्थमपि समासग्रहणं। शशशृङ्गम् इदम् अत्यन्तं मुख्यम्। वैयाकरणाश्च बौद्धपदार्थवादिनः इत्यस्य बाह्यपदार्थसत्ता नापेक्षते इत्यर्थः। बौद्धपदार्थो नाम बुद्धैः ये पदार्थाः स्वीकृताः ते अस्माकं पदार्थाः इति कुव्याख्यानं तु न कर्तव्यम्। अस्माकं बाह्यवस्तु सत्ता निरपेक्षेण वस्तु बुद्ध्या यः अर्थः प्रसिद्ध्यति। कुतः? शशशृङ्गमस्ति। शशशृङ्गं तु कस्यापि प्रमाणस्य विषयो न भवति, तस्य ज्ञानमेव न भवति इति इतरे वदन्ति। तत्र विकल्पाख्यवृत्तिविषयता एव, न तु आन्तरिकं यत् अन्तःकरणधर्मः यत् ज्ञानं
नैयायिकरीत्या आत्मधर्मः यज्ञानं तादृशज्ञानविषयता तु तस्मिन् नास्ति। कुतः शशशृङ्गमिति पदार्थः अस्ति चेत् तस्मिन् विषयता आयाति। शशस्य शृङ्गम् अप्रसिद्धम् इति कृत्वा शशशृङ्गं तु सुतरामसिद्धं। वन्ध्यापुत्रः शशशृङ्गम् इति शब्दे उच्चार्यमाणे बोधः भवतीव, परन्तु बोधो न भवति। बोधो नाम कः? तस्मिन् विषयता उत्पद्यते इत्यर्थः। तदेव नास्ति चेत् विषयता कुत्र उत्पद्यते? अतः तदर्थं तैः एतादृशस्थले ज्ञानापेक्षया विकल्पाख्यवृत्तिः इति स्वीकृतं। मानसिकः एव ज्ञानवृत्त्यपेक्षया विलक्षणः धर्मः। ज्ञानं नाम ज्ञानं कथं भवति इत्युक्तौ साङ्ख्यादयः एवं वदन्ति, यदा वस्तु पश्यामः वयं, इदं प्रत्यक्षेण खलु चक्षुषा इदं वस्तु पश्यामि। साङ्ख्यमते, वेदान्तिमते, मीमांसकमते सर्वत्रापि इयं प्रक्रिया वर्तते। यदा वस्तु पश्यामि, इदम् अहं चेत् तत्र गच्छामि, तदा एव तत् मम ज्ञायते। इतोपि सम्यक् वक्तव्यं चेत् अहं तद् भवामि चेदेव तद् मम ज्ञायते। किम् इदं भवद्भिः प्रायः न श्रुतं स्यात्। तद् मम तदा कदा ज्ञायते चेत् तत् चक्षुषा पश्यामि चेत् मम न ज्ञायते। अहं तद् भवामि, अहं ग्लास् भवामि चेदेव ग्लास् मम ज्ञायते। अहं ग्लास् भवामि वा? भवामि। कथम् इत्युक्तौ तेषां प्रक्रिया का अस्ति? अन्तःकरणं खलु। अन्तःकरणं नाम मनः यदि यदुच्यते तद् अन्तःकरणम् इत्युच्यते। अन्तःकरणं चक्षुरादिद्वारा बहिरागच्छति, बहिरागत्य विषयदेशं गच्छति। अन्तःकरणं तु अणुमात्रं गमनागमनयोग्यं गच्छति। अन्तःकरणम् अतिसूक्ष्मं, परन्तु तदस्ति, तद् गच्छति, गत्वा तत्र संलग्नं भवति। यावत्पर्यन्तम् अन्तःकरणं वर्तते तावत्पर्यन्तम् अहमस्मि। किम्? यावत्पर्यन्तम् अन्तःकरणं गच्छति तावत्पर्यन्तं जीवो नाम कः? अन्तःकरणोपाधिको जीवः इत्युच्यते। अन्तःकरणं नाम मनः। अन्तःकरणं यत्र वर्तते तत्र जीवो नाम जीवो नाम वर्तते। अतः इदानीं दर्शनकाले इदम् अन्तःकरणम् अत्र हृदयदेशमारभ्य तावत्पर्यन्तम् अन्तःकरणमस्ति। तत्र गमनद्वारं चक्षुः, चक्षुर्द्वारा बहिर्गत्वा तत्र अन्तःकरणं तत्र संलग्नं भवति। तावत्पर्यन्तं यः चैतन्यभागः वर्तते स सर्वोऽपि जीवः इत्युच्यते। अत एव तद् मम ज्ञानं जातं। तत् किं? मम खलु ज्ञानम् इति कृत्वा अहं यद्यपि शरीरस्थः अहम् अत्रैव भवामि, अन्तःकरणद्वारा तत्र प्रविष्टः तं विषयम् इति। तदर्थं ते एकां कथां वदन्ति। जलं ट्याङ्क् मध्ये स्थितं जलं केदारे यदा यज्यते, क्षेत्रे केदारः यदाकारो भवति तदाकारं जलं भवति। केदारश्चेत् चतुष्कोणाकारं, केदार नाम क्षेत्रं, तत् चतुष्कोणाकारं चेत् जलमपि चतुष्कोणाकारं भवति। तत् त्रिकोणाकारं चेत् जलमपि त्रिकोणाकारम्। एवमेव इदम् अन्तःकरणं बहिर्गत्वा वस्तु येन आकारेण वर्तते तदाकारम् इदम् अन्तःकरणं प्राप्नोति। इदम् अन्तःकरणं चक्षुरादिद्वारा तत्र गत्वा तदाकारं प्राप्नोति इति कृत्वा सः आकारः मयि आगच्छति। सः आकारः मयि आगतश्चेत् मम तद्विषयकं ज्ञानं भवति। अतः घटः इत्युक्तौ मम किं झटिति किं जातं? सः आकारोऽपि स्फुरति। अतएव अन्यथा ज्ञानं जातं तस्य अस्मिन् ज्ञाने युगवत् एकस्मिन् ज्ञाने जाते तत्रत्याः सर्वे अंशाः भान्ति। तत्रत्याः सर्वे अंशाः कथं भान्ति इत्युक्तौ तदात्मताम् अहं प्राप्तवान् इति। इदम् अवगन्तुं कश्चन कालः अपेक्षते। इयं नैयायिकं मुक्त्वा केवल नैयायिकः एव इमां प्रक्रियां न स्वीकरोति। तं मुक्त्वा सर्वे तान्त्रिकाः नाम वैयाकरणाः अपि। अस्माकं पक्षेपि इन्द्रियाणां स्फोटवादिनः खलु वयं। स्फोटवादेपि एवमेव प्रक्रिया इन्द्रियाणां तत्रत्य आवरणभङ्गावेव। इदं तु वाक्यपदीयादिषु व्यवस्थाप्यते। तद्वत् अत्र तादृशं ज्ञानम् इदानीं इदं सर्वं मया किमर्थम् उक्तं?
ज्ञानम् इति पदार्थः तदा एव भवति प्रत्यक्षं ज्ञानम् इति चिन्तितम्। प्रत्यक्षं ज्ञानं वस्तु अस्ति चेत् वस्तुना सह सम्बद्धं चेदेव ज्ञानं भवति। परोक्षं ज्ञानं यद्यपि वस्तुना सम्बद्धं नास्ति, विषयो न गृह्यते, अनुमीयते खलु, परन्तु वस्तु पूर्वं ज्ञातं स्यात्। पूर्वं तादृशं वस्तु पूर्वमेव वह्निः, पर्वते वह्निं यः अनुमिनोति तस्य वह्निपदार्थे एव न ज्ञायते चेत् पर्वते वह्निम् अनुमिनोति इत्युक्तौ कः बोधः स्यात्? पूर्वं तेन पदार्थेन सम्बन्धो भवेत्, इदानीं पर्वतेन सह सम्बन्धो न गृहीतः, व्याप्त्या हेतुना पर्वते वह्निम् अनुमिनोति। यः बालः वह्निमेव न जानाति सः पर्वते वह्निम् अनुमिनुयात् वा? जन्म प्रभृति वह्निमेव न जानाति सः पर्वते वह्निरस्ति इति हेतुना अनुमीयात् वा? धूमं दृष्ट्वा खलु। तद्वत् धूमदेव व्याप्तिग्रहः यः अस्ति सः अन्येन प्रमाणेन, प्रत्यक्षेण वा, व्याप्तिः प्रत्यक्षेण इति मया नोच्यते, परन्तु अनयोः यः साध्यहेतोः यः सम्बन्धग्रहः प्रमाणान्तरेण ज्ञातव्यः, ज्ञाते प्रमाणान्तरेण तदा पक्षे अस्माभिः अनुमातुं शक्यते इति स्थितिः। अतः भवतां ज्ञानम् इति यद् भवति तद् वस्तुनि विद्यमाने एव भवति। शशशृङ्गं तु नास्ति एव। इदं सर्वं मया किमर्थम् उक्तं? ज्ञानम् इति यः पदार्थः सः वस्तु अस्ति चेदेव भवति। शशशृङ्गमिति परन्तु शशशृङ्गस्य ज्ञानं तु नैव भवितुमर्हति, परन्तु शशशृङ्गमिति व्यवहरामः। किं तदर्थं तैः किं क्रियते? विकल्पाख्यवृत्तिः। वस्तुशून्यो विकल्पः, शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः इति सांख्यकारिका वर्तते। शब्दज्ञानानुपाती, शब्दज्ञान अनुपतनशीलः इति। यदा शशशृङ्गम् इति वदति तेन सह अनुपतन् कश्चन वृत्तिर्भवति। अयं वृत्तिरेव विकल्पाख्यवृत्तिः, अयं न ज्ञानवृत्तिः, परन्तु ज्ञानवदेव भाति, परन्तु ज्ञानमिति वक्तुं न शक्यते, विषयो नास्ति इति कृत्वा। शब्दज्ञान सूत्र न कारिका इति मन्ये। शब्दज्ञानानुपाती योगदर्शने शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः कारिकायामपि अस्ति। उभयत्रापि नास्ति वा? वस्तुज्ञानानुपाती वस्तुशून्य सूत्रं वा स्यात्? अस्ति वा? वस्तु भवतु, अस्ति खलु, वाक्यं तु अस्ति खलु। समीचीनं। कारिकायां नास्ति वा? भवतु, अनन्तरं पश्यामः। वस्तु किं शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः इति उच्यते। वस्तुज्ञान तत्र तदनुसारेण विकल्पाख्यवृत्तिः। परन्तु अस्माकं मते किमस्ति? तस्य ज्ञानं मा भूत्। इदानीं स तु शब्दस्तु अस्ति खलु। अस्माकं पक्षे कः क्लेशः? सः पदार्थ इतरेषां तु शब्देन सह कार्यं नास्ति, सः अर्थः अस्ति नास्ति इति विचार्य तत्र ज्ञानमपि केचन वदन्ति, ज्ञानं विकल्पः इति वदन्ति। तेषां यः श्रमः नास्ति सः श्रमः अस्माकं वर्तते। सः शब्दः साधुर्वा इदानीं पदार्थः प्रसिद्ध्यतु मा वा प्रसिद्ध्यतु, वन्ध्यापुत्रः अपि अथवा किं द्वितीयं शशशृङ्गम् इति शब्दस्तु वर्तते खलु। अयं शब्दः साधुर्वा न वा? यदि अर्थो नास्ति, अर्थवत्वमपि नास्ति, अर्थवत्वाभावे प्रातिपदिकत्वं नास्ति। इदानीं शशशृङ्गं नास्ति इति कृत्वा अर्थवत्वं वक्तुं न शक्यते। वस्तुतः पदार्थो नास्ति खलु। अतः श्रुत्याः अर्थवत्वं नाम वस्तुसत्ता एव खलु। वस्तुसत्ता तु नास्ति, यतः प्रातिपदिकसंज्ञा वक्तुं न शक्यते। प्रातिपदिकसंज्ञायाः अभावे प्रयोगः कर्तुं न शक्यते। तर्हि शशशृङ्गं नास्ति इति भवता द्वितीया विभक्तिः प्रयोगोऽपि क्रियते खलु। शशशृङ्गं नास्ति, शशशृङ्गः तुच्छः इति प्रयोगः प्रथमा विभक्तेः प्रयोगः, द्वितीया विभक्तेः प्रयोगः क्रियते। तत् कथम् इति पृष्टे तदर्थं यदि तदा मध्ये वान्तरशङ्का कृता। भवतु समासवदन् किमर्थम् इत्युक्तौ निरर्थकाः तुच्छादयः ये शशशृङ्गादयः सन्ति तेषां पदसंज्ञा सिद्धि, तेषां प्रातिपदिकसंज्ञा सिद्ध्यर्थम् इति भवतु। अतः नियमो न सङ्गच्छते इत्युक्तौ शशशृङ्गादिपदानां च बौद्धे तस्मिन् शक्तिरिति न तदर्थमपि
समासग्रहणमिति बोध्यम्। इदं तु प्रकरणं मञ्जूषायां महत् प्रकरणं बौद्धवादः इति। बौद्धवादस्तु अस्माभिः अवश्यं स्वीकर्तव्यः। अस्माकं तु बुद्ध्या बाह्यवस्तुसत्ता नापेक्षते। यद्यपि शशस्य शृङ्गं न प्रसिद्ध्यति परन्तु बुद्ध्या तत् कल्पयितुं शक्यते खलु। स्वाप्निकपदार्थेषु बुद्धिः यत्र विलक्षण बुद्धौ किं सौकर्यमस्ति चेत् स्वप्नः तादृशः आयाति। मम शिरः अहं चित्वा मम हस्ते स्थापयित्वा अहं चलं भवामि, तादृशाः स्वप्नाः आगच्छन्ति खलु। स्वप्नस्तु अत्यन्तं विचित्रः खलु। तादृशः स्वप्नः आयाति। भाष्यकाराः वदन्ति स्वकीयशिरः छित्त्वा स्वकीयहस्ते एव स्थापयित्वा सः गच्छन् भवति। एतादृशस्वप्नः आगच्छन्ति, सम्भावयितुमेव न शक्यन्ते खलु तादृशः स्वप्नः। अतः सः कः पदार्थः? बौद्धपदार्थः। सः बौद्ध एव खलु पदार्थः। स्वप्ने स्वप्ने गजः भाति वा न वा? संवृत्ति तस्य संवृतम् इति नाम, संवृतिः इति नाम गजस्य स्थानार्थम् अत्र अवकाशः अस्ति वा? मम नेत्रयोः अन्तः गजस्य स्थानार्थम् अवकाशः अस्ति वा? तस्य रोड् कृते अवकाशः अस्ति वा? कथं भाति भोः? व्याकरणापेक्षया वेदान्तः समीचीनः ज्ञायते वा? इदं सर्वम् अस्माकम् अनुभवं समीपं नयति। संवृत्ति खलु। गजस्य स्थानार्थम् अवकाशः अस्ति वा? परन्तु गजः सम्यक् भाति वा न वा? मार्गादिकं भाति वा न वा? प्लेन् सर्वं भाति। कथम् इदं सर्वं कथं नाम तर्हि अनेन किं ज्ञायते? इदं मया किमर्थमुक्तं? पदार्थभानार्थं तु वस्तुसत्ता नापेक्षते इति। अनेन वस्तुसत्ता एव निर्बन्धः अस्ति चेत् भवतां नेत्रयोः मध्ये गजस्य भानं न स्यात्। भवतां नेत्रयोः स्वप्नकाले भवतां मार्गादीनां भानं न स्यात्। पुरुषस्य अस्मिन् स्थाने इदं तु वक्तुं न शक्यते। स्वप्नं तु अन्यत्र भवति। अन्यत्र कुत्र भवति? अत्रैव। अन्यत्र भवति चेत् तद् अनेकाः आपत्तयः। अन्यत्र चेत् एतदपेक्षया अन्यत्र स्वप्नो भवति चेत् उत्थानकाले सः कुत्र स्यात्? तत्र स्यात्। अत्रैव अस्ति इति कृत्वा अवश्यं स्वप्नः अत्रैव अस्ति इति अङ्गीकर्तव्यं। यदा स्वप्नः अत्रैव अस्ति अत्र तु गजादीनां स्थानं नास्ति। गजादीनां स्थानं नास्ति चेदपि गजः भाति। तर्हि किं? वस्तुसत्ता नापेक्षते, बुद्ध्या कल्पनमात्रम् इति यदा उच्यते तदा अस्मिन् संवृत्तिदेशे गजः कल्प्यते चेत् शशस्य शृङ्गं कल्पयितुं न शक्यते। कल्प्यताम् इति कृत्वा बौद्धम् अधार्थं स्वीकृत्य शशशृङ्गोऽपि शब्दः अर्थवानेव इति कृत्वा अर्थवत् शब्दस्वरूपम् अर्थवत् पूर्वसूत्रेणैव प्रातिपदिकसंज्ञा सिद्धा। तेन प्रातिपदिकसंज्ञा नापेक्षते। तदर्थमपि समासग्रहणं नियमार्थम् इति वक्तुं न शक्यते। व्याकरणं व्याकरणरीत्येव न पाठनीयम्। इतरशास्त्रयोजनापि क्रियते चेत् स्वारस्यकं भवति। यत्र सङ्घाते इति सजातीयापेक्षनियमस्यैव औचित्यादिति बोधः। इदं सर्वं पठितमेव, कोऽपि विशेषो नास्ति। प्रत्ययो न इति पूर्वभागप्रभृतिको न इत्यर्थः। मूलोक्तमेव। मूलोक्तापेक्षया यत्र विशेषं वदति तत्रैव स्पृशामि। यत्र पूर्वभागस्य इदमपि उक्तं। द्वितीयः मूल नियमशरीरद्वयम् उक्तं। द्वितीयनियमशरीरग्रहणे हेतुं वदति। तत्र पूर्वभागस्य भत्वात् पूर्वो भागः पदमित्यत्र च पदशब्देन पदसंज्ञकग्रहणम् इति भावः। नन्वत्र पक्षे गवित्ययमाः इत्यादौ दोषः। गो इत्यादीनां सुबन्तत्वाभावेन पदत्वाभावात् वृषण्वसुः इत्यादि समासे पूर्वभागस्य भत्वेन तत्साजात्येन पूर्वो भागः पदम् इत्यर्थ लाभ असम्भवश्च। इदं मया प्रायः उक्तम्। प्रथमपक्षं स्वीकृत्य द्वितीयपक्षस्वीकरणे वृषण्वसुः इति एकं लक्ष्यं स्वीकृत्य यत्र सङ्घाते पूर्वो भागः पदम् इत्युक्तौ नियमो न लभ्यते। वृषणश्वश्वयोः इत्यनेन सूत्रेण अत्र भसंज्ञा विधीयते इति कृत्वा यत्र सङ्घाते पूर्वभागः पदं समासे सर्वत्र पूर्वो भागः पदमेव इति निर्बन्धो नास्ति इति कृत्वा तादृश नियमशरीरं न लभ्यते इत्यत्र अनेनैव शब्दरत्नकारेणैव प्रतिपादितं। मया एकः अंशः योजितः। तेन द्वौ उक्तौ। गवित्ययमाः इत्यत्र अनुकरणस्थले गो इति शब्दप्रयोगः खलु। अनुकरणे सर्वे शब्दाः साधवः। कुतः?
तदीयं खलु अनुकरणं गो इति इत्यत्र गो इति सुबन्तं नास्ति चेत् पदत्वं नास्ति इति कृत्वा सुबन्तत्वाभावेन पदत्वाभावात् यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न तादृशसमुदस्य चेत् यत्र वाक्ये पूर्वभागः पदं भवति तादृशवाक्यस्यैव व्यावृत्तिः स्यात् गवित्ययमाः इति वाक्ये गो इति पूर्वभागः पदं नास्ति इति कृत्वा इदं नियम्य गोटौ न स्यात् तत्र पुनः गवित्ययमाः इति समुदायात् प्रातिपदिकत्वं स्यात् इति आपत्तिः कृता तदर्थं यथा यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न इति नियमानुसारेण एतादृश मूलकौमुद्युक्तनियमः स्वीक्रियते चेत् गवित्ययमाः इति समुदायस्य वाक्यत्वावृत्तिः कुतः यत्र सङ्घाते पूर्वभागः पदं गो यत्र नियमेन किं नियम्यते यस्मिन् समुदाये पूर्वभागः पदं भवति उत्तरस्तु प्रत्ययो न तादृशस्य समुदायस्य चेत् भवति तर्हि समासस्यैव रामो ग्रामं गच्छति इत्यत्र वाक्यस्य न भवति कुतः यत्र सङ्घाते पूर्वभागः पदमस्ति उत्तरस्तु प्रत्ययो न तादृशस्य समुदायः रामो गच्छति राज्ञः पुरुषः इत्युक्तौ राज्ञः पुरुषः इत्यत्रैव प्रातिपदिकसंज्ञा जाता रामो ग्रामं गच्छति परन्तु यत्र गवित्ययमाः इत्यत्र गो इति प्रातिपदिकं गो इति पदं नास्ति तद् केवलं प्रातिपदिकमात्रं यत्र सङ्घाते पूर्वभागः पदमिति तद् स्वीकर्तुं न शक्यते अतः नियमेन तद् व्यावर्त्यं न भवति चेत् अवश्यम् अर्थवदधातुर गवित्ययमाः इति वाक्यम् अप्रत्यान्तं प्रत्ययभिन्नं प्रत्यान्तं भिन्नम् अर्थवच्छब्दस्वरूपं जातं इति कृत्वा विशिष्टस्य प्रातिपदिकसंज्ञा स्यात् इति किं समासग्रहणस्य नियमार्थत्वेपि पुनः गवित्ययमाः इत्यादौ दोषः अस्ति इत्यभिप्रायेण किं कृतं मनोरमाकारेणैव यद्वा प्रकृतिप्रत्ययभाव अनाबन्धसङ्घातनियमोऽस्तु इत्यनेन तस्य वारणं कृतम् यद्यपि नियमोऽस्तु इत्यनेन यथा कथञ्चित् इत्युच्यते परन्तु अयमेव तस्य पक्षः इति ज्ञायते कुतः गवित्ययमाः इत्यादौ दोषः अस्ति परन्तु शब्दरत्नकारेण तत्र द्विधा व्याख्यानम् अनुकरणस्थले तत्रैव तैः कश्चन विशेषः अर्थः किं यद्वा प्रकृतसूत्रे भाष्ये तु तत्र इदमुक्त्वा यद्वा मूलकारेण किमुक्तं यद्वा प्रकृतिप्रत्ययभाव अनाबन्धसन्धातविषयकः नियमोऽस्तु इति प्रकृतसूत्रे भाष्ये तु अर्थवत्समुदायानां समासग्रहणं नियमार्थमित्युक्तम् अत्र तन्त्रेण षष्ठी तत्पुरुषः कर्मधारयश्च तत्र षष्ठी समासे अर्थवदित्यस्य स्वातन्त्र्येणापि प्रयोगार्हः अर्थवदित्यर्थः गवित्ययमाः इत्यादौ अनुकरणस्य अनितिपरस्यापि प्रयोगदर्शनेन तत्त्वमस्त्येव प्रकृतिप्रत्ययसमुदायस्य तु न व्यावृत्तिः प्रत्ययस्य स्वातन्त्र्येण प्रयोगार्हार्थवत्वाभावात् स्वरूपसूत्रे भाष्ये सुबन्तानामित्यनेन इदमेव उपलक्ष्यते इति स्पष्टमेव कैयटेन उक्तमिति बोध्यम् अनेन तु मूलकारोक्तम् उभयं व्यावर्तयति शब्दरत्नकारः किं मूलकारेण तु स्वकीयः प्रथमपक्षः स्वयमेव वारितः सः प्रकृतिप्रत्ययभाव अनाबन्धस्य इति तदपि वस्तुतः नापेक्षते तदपि गौरवग्रस्तमेव अस्ति कुतः सूत्रं तु किं वदति पूर्वस्मिन् सूत्रे अर्थवत्पदं वर्तते अस्मिन्नपि सूत्रे अर्थवत्पदम् अनुवर्तते इति तस्य आवृत्तिं करोतु तद् विद्यमानैरेव पदैः यदा अर्थः उत्पादयितुं शक्यते भवती प्रकृतिप्रत्ययभाव साजात्यपर्यन्तं गत्वा समासशब्दस्य एतादृशस्वभावः इति पर्यन्तम् आलोच्य किमर्थम् एतावत् क्लेशः अनुभोक्तव्यः सूत्रे अर्थवत्पदमस्ति उत्तरसूत्रेपि अर्थवत्पदम् अनुवृत्तम् अयमेव खलु कलहः एवं कुर्वन्तु अर्थवत् तत्र तस्य शब्दस्य आवृत्तिं करोतु अर्थवान् अर्थवान् इति अर्थवतां मया भाष्यकारेण उक्तम् अर्थवत् समुदायानाम् इत्युक्तं तस्मिन् भाष्ये अर्थवत् शब्दस्य आवृत्तिं करोतु एकः कर्मधारयसमासः एकः षष्ठी तत्पुरुषः अर्थवतां शब्द समुदायानाम् अर्थवतां शब्दानाम् अर्थवान् यः समुदायः तत्र चेत् भवति तर्हि समासस्यैव इति नियमशरीरं वदतु अत्र तन्त्रेण षष्ठी तत्पुरुषः कर्मधारयश्च तत्र तर्हि अर्थवदित्यस्य कः अर्थः षष्ठी समासे अर्थवता
कुत्र षष्ठी इदमेव अर्थवान् खलु अर्थवतां समुदायः भाष्ये अर्थवत् समुदायः इति अर्थवत् शब्दे केवलम् अर्थवत् शब्दः समासो नास्ति इति कृत्वा अर्थवत् समुदायः समासः षष्ठी तत्पुरुषसमासः केवलम् अर्थवत् शब्दे कर्तुं न शक्यते खलु अर्थवत् समुदायः स्वीकर्तव्यः भाष्ये अर्थवत् समुदायानां समासग्रहणं नियमार्थम् इति भाष्यकारैः यदुक्तं तत्र अर्थवत् समुदायशब्दः स्वीकर्तव्यः अर्थवत् समुदायः इत्यत्र समासद्वयम् अर्थवतां समुदायः अर्थवान् समुदायः इति अर्थद्वयं स्वीकर्तव्यम् अर्थवतां समुदायः इत्यस्मिन् षष्ठी तत्पुरुषे तत्र अर्थवताम् इत्यस्य षष्ठ्यन्तस्य कः अर्थः इत्युक्तौ स्वातन्त्र्येण प्रयोगार्हः अर्थवताम् इति अर्थः वक्तव्यः कः अर्थः जातः स्वातन्त्र्येण प्रयोगार्हार्थवतां शब्दानां यः समुदायः अर्थवान् सः तस्य चेत् भवति तर्हि समासस्यैव इति एवं व्याख्यानस्य कः उपयोगः इत्यादौ गवित्ययमाः इत्यादौ दोषो नास्ति गो इति गवित्ययमाः इत्यत्र गवित्ययमाः इत्यादौ अनुकरणस्य अनितिपरस्यापि प्रयोगसत्त्वेन तत्त्वमस्त्येव किमस्ति तत्त्वम् अर्थवत् समुदायत्वमस्ति इदानीं किं कर्तव्यं दीक्षितस्य अस्य शब्दरत्नकारस्य बुद्धिं पश्यतु इदानीं समासग्रहणकृतनियमेन गवित्यय यथा रामो ग्रामं गच्छति इति वाक्यं व्यावर्त्यते तथा गवित्ययमाः इत्यपि वाक्यं व्यावर्तते इति वक्तव्यम् पूर्वोक्तनियमानुसारेण तु रामो ग्रामं गच्छति इति वाक्यं व्यावृत्तं चेदपि गवित्ययमाः इति वाक्यं तु न व्यावृत्तम् इति परन्तु न व्यावृत्तम् अतः रूपान्तरं वक्तव्यं प्रकृतिप्रत्ययभावा नापन्ना इति तावत्पर्यन्तं मा गच्छन्तु भाष्यकारैः अर्थवतां समुदायानां समासग्रहणं नियमार्थम् इत्युक्तं खलु तत्र कर्मधारयसमासः षष्ठी तत्पुरुषश्च स्वीकृत्य अर्थवतां समुदायानाम् अर्थवान् यः समुदायः अर्थवतां शब्दानाम् अर्थवान् यः समुदायः तादृशस्य समुदायस्य चेत् भवति तर्हि समासस्यैव इति उच्यते चेत् इदानीं राज्ञः रामो ग्रामं गच्छति इति वाक्ये सः अर्थवतां शब्दानां समुदायः अर्थवांश्च समुदायः इति कृत्वा अतः सोऽपि तादृशः राजपुरुषः राज्ञः पुरुषः इत्यत्रापि अर्थवतां समुदायः अर्थवांश्च समुदायः उभयोः प्रसङ्गे समासस्यैव भवति गवित्ययमाः इत्यपि तादृशमेव कुतः स्वातन्त्र्य षष्ठी तत्पुरुषे अर्थवताम् इति शब्दस्य कः अर्थः उक्तः स्वातन्त्र्येणापि प्रयोगार्हः अर्थवत् शब्दः इदानीं शङ्का भवति गो इति शब्दस्य गौः इति शब्दस्य तु स्वातन्त्र्येण प्रयोगार्हः नास्ति केवल प्रकृति प्रत्ययरहितस्य गो इति शब्दस्य प्रयोगः अस्ति वा न वा इति चेत् अस्ति इति वदति कुतः यदि न स्यात् अनुकरणं च अनितिपरम् इति सूत्रकाराः अनितिपरस्यापि अनुकरणस्य शब्दस्य स्थितिं कल्पयन्ति तेन किं ज्ञायते अनुकरणं सर्वदा इतिपरमेव प्रयोक्तव्यं न इतिरहितस्यापि अनुकरणस्य प्रयोगः अस्ति इति ज्ञायते गो इति शब्दः अर्थात् भवता अनुकरणस्थले गो इति वक्तव्यं नास्ति सः गो अवोचतु इत्यपि वक्तुं शक्यते प्रयोगबाहुल्यानुसारेण वक्तव्यं किं वदति सः गौः इति वक्तव्ये गो इति अवोचतु इति यदा अनुकरणं करोति प्रायः अनुकरणस्थले सर्वत्र इतिपरत्वं श्रूयते परन्तु सूत्रकारः स्वयं वदति अनुकरणम् अनितिपरमपि अनुकरणं भवति तेन किम् अनुमीयते सः गो इत्यब्रवीत् इत्येव वक्तव्यस्य निर्बन्धो नास्ति सः गो अब्रवीत् गो इत्यब्रवीत् इत्यर्थः तस्य इति शब्दपरत्वे यः अर्थः स एव अर्थः इति शब्दः किमर्थं प्रयुज्यते तस्य अर्थविपर्यासक यथा नवेति विभाषा इत्यत्र यः अर्थः उक्तः तद्वत् अत्र योजनीयः यदा अतः अनुकरणस्यापि स्वातन्त्र्येण प्रयोगो वर्तते इति ज्ञायते अतः सः अर्थवान् एव भवति इति कृत्वा सः अर्थवान् समुदायः अर्थवतां शब्दानां समुदायश्च इति कृत्वा तत्र यथा अनेन सूत्रेण यथा रामो ग्रामं गच्छति इत्यत्र प्राप्तिः तथा
अत्रापि कुत्र गवित्ययमाः इत्यत्रापि तादृशी एव प्राप्तिरस्ति इति कृत्वा समासग्रहणनियमार्थम् इत्युच्यते चेत् उभयोरपि व्यावृत्तिर्जाता इति कृत्वा भवद्भिः विलक्षण किं विलक्षणनियमशरीरकल्पनायाः प्रयोजनं नास्ति। सूत्रे विद्यमानैरेव पदैः इदं नियमशरीरं स्वीकर्तुं शक्यते इति। इयं शङ्का स्यात्, नियमशरीरं मयापि कल्पनीयं त्वयापि कल्पनीयं। ग्रन्थकारः किं चिन्तयति? साक्षात् भाष्यकारैः अर्थवतां समुदायानां समासग्रहणनियमार्थम् इति यदा उक्तं तत् अत्यन्तं परमप्रमाणैः भाष्यकारैः यः अर्थः उक्तः तयैव रीत्या उत्पादयितुं शक्यत्वे तं पन्थानं त्यक्त्वा प्रकृतिप्रत्ययभाव अनापत्तिः इति रीत्या अनुधावने हेतुर्वक्तव्यः। तत्र हेतुर्नास्ति इति। दीक्षितानामपि दोषो नास्ति। दीक्षितानां तु वयं विशेषः भाष्यकारैः यथा उक्तं तथैव वक्तव्यम् इति को निर्बन्धः इत्यभिप्रायेण उक्तं खलु। सर्वेषाम् अप्रोच्मेण्ट् इति विलक्षणं भवति। भाष्यकारेण तथा उक्तम् अर्थवतां समुदायानां समासग्रहणं नियमार्थम् इत्युक्तं। मयापि तथैव किमर्थं वक्तव्यं? प्रकृतिप्रत्ययभाव अनापन्नसमुदायस्य इति ब्रवीमि, दोषो नास्ति। परन्तु अयं किं वदति, शास्त्रे यदा व्यवहारः क्रियते, शास्त्रे प्रमाणं किञ्चित् यदा पृच्छ्यते तदा भाष्यकाराद्युक्तमेव स्वीक्रियते चेत् यत्र भवताम् अपेक्षा वर्तते भाष्यप्रामाण्यादिति खलु वदन्ति। पित्रोः सकाशात् येन धनं स्वीक्रियते तेषां सम्पत्तिः अनुभूयते चेत् ऋणमपि स्वीकर्तव्यं खलु। उभयोः यः अनुभोक्ता स एव खलु पुत्रः। अहं तु तत्र सम्पत्तिं स्वीकरोमि ऋणं न स्वीकरोमि इत्युक्तौ अर्थजनितीयं स्यात्। तद्वत् यत्र यत्र भाष्यप्रामाण्यमपेक्षते भाष्यकारस्य उपरि पादनीयं भाष्यप्रामाण्यादिति इतरखण्डनावसरे भाष्यविरोधादित्युच्यते। यत्र अपेक्षते तद् भाष्यकारोक्तमेव स्वीकर्तव्यं। किमर्थम् इत्युक्तौ भाष्यकारोक्तमेव स्वीकर्तव्यं यदि भवन्तः वारयन्ति तदा किं स्यात्, यदा भाष्यप्रामाण्यं स्वीकृत्य इतरखण्डनं क्रियते तत् स्वीकृत्य किमर्थं खण्ड्यते इत्यपि प्रष्टुं शक्यते खलु। अतः भाष्यप्रामाण्यं स्वीक्रियते चेत् उभयत्रापि स्वीकर्तव्यं। प्रतिपादनेपि भाष्यप्रामाण्यमपेक्षते निराकरणेपि भाष्यप्रामाण्यमपेक्षते इति पन्थानमनुसृत्य एव गन्तव्यम् इत्यभिप्रायेण शब्दरत्नकाराः अर्थवतां शब्दानां समासग्रहणनियमार्थम् इत्युक्तं खलु। तदाधारीकृत्यैव नियमशरीरं कल्पयन्तु। अतः शब्दरत्नकारमते उभयो उपर्युक्त समासग्रहणं नास्ति। इदमेव उक्तम् उपरोक्तनियमः इति। बहुत्र हिन्दी व्याख्यातारः भवन्ति खलु। अहं कस्यापि दूषणं न करोमि, परन्तु उपरोक्त इति एकं शब्दप्रयोगं कुर्वन्ति। उपरोक्त इति शब्दस्तु हिन्दी हिन्दी व्याख्यातारः यदा संस्कृतं लिखन्ति ते संस्कृते विपरोक्तप्रकारेण इति। उपरशब्द एव नास्ति अस्माकम्, उपर्युक्तप्रकारेण इति वक्तव्यं। तदर्थं किं कल्पयन्ति, मनुष्यस्य स्वभावः उपरशब्दोऽपि संस्कृते अस्ति इति कल्पयन्ति। किमर्थं कल्पनीयं? भाषावशात् दोषः आगतः, सः त्यक्तव्यः। उपर्युक्तप्रकारेण उपरिशब्द एव प्रसिद्धः, उपरशब्दस्तु लोके प्रसिद्धः, तन्न निराक्रियते। तत् संस्कृत अस्माभिः लिखितस्य प्रामाण्यं कल्पनीयम् इति शास्त्रस्य निहीनता न कर्तव्या इति कृत्वा उपर्युक्तप्रकारेण नियमद्वयमपि न कल्पनीयं। भाष्यकारैरुक्तरीत्या अर्थवान्यः समुदायः तादृशस्य समुदायस्य चेत् भवति तर्हि समासस्यैव इति स्वीकरोतु। तादृशः समुदायः समास एव, न गवित्ययमाः इति, न रामो ग्रामं गच्छति इति कुत्रापि अनिष्टापत्तिर्नास्ति। इदं सर्वं प्रायः अस्माभिः पठितम्। कृद्ग्रहणपरिभाषा अपि आलोचिता। भवतु। अत्र प्रायः विषयः समाप्तः। भवतां काश्चन जिज्ञासाः, अस्माकं तु वस्तुतः जिज्ञासकर्ता तु स्वपिति अद्य।